श्री राम जय जय राम, श्री राम जय जय राम। नारायण समारंभां शंकराचार्य मध्यमां अस्मदाचार्य पर्यन्तां वंदे गुरु परंपराम्। ओम श्री गुरुचरण सरोज रज निज मन्मुख सुधार वन्नो रघुबर विमल सुजोदायक फलचार। ओम श्री सीतारामचंद्राभ्यां नमः, उमा महेश्वराभ्यां नमः। ओम श्री एकादश दक्षिणेश्वर धाम सरकार ते नमः। श्रीमद्भगवद्गीता अथ चतुर्दशोऽध्याय। श्री भगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमम् यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः। इदं ज्ञानमुपाश्रित्य मम साधर्ममागताः सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च। मम योनिर्महद्ब्रह्मो तस्मिन् गर्भं दधाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत। सर्वयोनिषु कौन्तेये मूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्योनिरहं बीजे प्रदः पिता। तत्र सत्त्वं निर्मलत्वात् प्रकाशकत्मनामयं सुखसंगेन बध्नाति ज्ञानसंगेन च नघ। रजो रागात्मकं विद्धि तृष्णासंगम समुद्भवं तन्निबध्नाति कौन्तेय कर्मसंगेन देहिनम्। तस्तमस्त्वा ज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत। सत्वं सुखे संजयति रजः कर्मणि भारत ज्ञानमावित तु तमः प्रमादे संजयत्युतो। रजस्तमश्चाभिभूय सत्वं भवति भारत रजः सत्वं तमश्चैव तमः सत्वं रजस्तथा। सर्वोद्धारेषु देहे अस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् द्विविधं सत्वमित्युचो। लोभा प्रवृत्तिरारम्भः कर्मणामसमः स्पृहा रजस्येतानि जायन्ते विविधे भरतर्षभ। अप्रकाशो अप्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विविधे कुरु नन्दन। यदा सत्ये प्रविद्धे तु प्रलयं याति देहभृत् तदोत्तम विदां लोकानमलान् प्रतिपद्यते। रजसी प्रलयं गत्वा कर्मसंगिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते। कर्मणः सुकृतस्याहो सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसा फलम्। सत्त्वात् संजायते ज्ञानं रजसो लोभेव च प्रमाद मोहौ तमसो भवति अज्ञानमेव च। ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसाः। नान्यं गुणेभ्यः कर्तारं यदा द्रष्टुमपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति। गुणानेतानतीत्य त्रीन् देहि देहसमुद्भवान् जन्म मृत्यु जरा दुःखैर्मुक्तो अमृतमुष्णते। जन्म मृत्यु जरा दुःखैर्विमुक्तो अमृतमश्नुते। अर्जुनवाच कैर्लिङ्गैः स्त्रीन् गुणान्नेतानतीतो भवति प्रभो किमाचारः कथं चैतान् स्त्रीन् गुणान् न निवर्तते। श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति। उदासीनो वदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्ते इत्येव यो अवतिष्ठति नेङ्गते। समः दुःख सुखा स्वस्था समलोष्टास्म काञ्चनः तुल्यप्रिया प्रियो स्त्रीधीरस्तुल्यनिन्दात्मसंस्तुति। मानापमानयोस्तुल्यस्तुल्यो मित्रादिपक्षयोः सर्वारंभ परित्यागी गुणातीता स उच्यते। मां च यो अव्यभिचारेण भक्ति योगेन सेवते मां च यो अव्यभिचारेण भक्ति योगेन सेवते सगुणान् मतीत्य तान् ब्रह्मभूयात् कल्पते।
ब्रह्मणो हि प्रतिष्ठाः ममितस्याभ्यस्य च शाश्वतस्य च धर्मस्य सुखस्य एकान्तिकस्य च। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे गुणत्रय विभाग योगो नाम चतुर्दशोऽध्यायः। श्रीराम जय राम जय जय राम, श्रीराम जय राम जय।